पादमज्जामस्वपूर्वां गजनाथा प्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वीगर्भसमुद्भिन्ना नानाव्रीहस्वरूपिणीं पशुसंवत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। नमात्पर्यं न च क्रोधो न भीतिर्न च केदधिः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्तीं च संतान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्दात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृततत्त्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैण्यसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजया लक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मी समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिरपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मी स्तुतिर्भवेत्।